गीता महात्म्य। गीता शास्त्रमिदं पुण्यं यः पठेत् प्रयत पुमान् विष्णो पदमवाप्नोति भयशोगादिवर्जिता। गीताध्ययनशीलस्य प्राणायाम परस्य च नैव सन्धिः पापानि पूर्वजन्म कृतानि च। मलनिर्मोचनं पुंसा जलस्नानं दिने दिने सकृद्गीताम्भसि स्नानं संसारमलनाशनम्। गीता सुगीता कर्तव्या किमन्यै शास्त्रविस्तरै। या स्वयं पद्मनाभस्य मुखपद्माद्विनिसृतं भारदामृतसर्वस्वं विष्णोर्वक्त्राद्विनिसृतं। गीता गङ्गोदकं पीत्वा पुनर्जन्म न विद्यते। एकं शास्त्रं देवकी पुत्र गीतमेगो देवो देवकी पुत्र एव। एगो मन्त्रस्तस्य नामानि यानि कर्माप्येगं तस्य देवस्य सेवा। ॐ नमो भगवते वासुदेवाय।